नमस्कारः। अहं कथा वदामि। सर्वे कथा जानन्ति। पुनः अहं वदामि। चतुरः काकः। एकः काकः अस्ति। तथा ग्रीष्म ऋतुः अस्ति। काकः पिपासा अस्ति, जलं नास्ति। काकः तत्र पश्यति, जलं नास्ति। काकः अत्र पश्यति, जलं नास्ति। कुत्रापि जलं नास्ति। काकः कष्टेन बहुदूरं गच्छति। काकः एके घटं पश्यति। घटे स्वल्पेन जलमस्ति। काकः चिन्ता करोति, एक उपायं करोति। काकः गच्छति, शिलाखण्डम् आनयति, घटे स्थापयति। काकः गच्छति, शिलाखण्डम् आनयति, जले घटे स्थापयति। काकः गच्छति, शिलाखण्डम् आनयति, घटे स्थापयति। पुनः पुनः शिलाखण्डं स्थापयति। जलम् उपरि उपरि आगच्छति। काकः बहु सन्तोषेण जलं पिबति, अन्यत्र चलति। नीति: मम जीवने कष्टम् अस्ति। तत्समये अहं चिन्तां करोमि, उपायं कृत्वा कार्यं करोमि। जीवनं सन्तोषं भवति। धन्यवादः।